प्रार्थना यथा शक्तिं समर्पयामि। जय बोलो महागणपति की जय। प्रणम्य हृदयदेवं गौरीपुत्रं विनायकं भक्तावादं वरेन् नित्यं आयुक्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजपक्षं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं पालचन्द्रं च दशमं विनायकम् एकादशं गणपतिं द्वादशं गजाननं द्वादशैतानि नामानि यः पठेत् भक्तिमान् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपतिस्तोत्रं चतुर्पादे पदं लभेत् सर्वत्रेण सिद्धिं च लभते नार्थसंशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पयेत्। ततो विश्वाभवनाविवेश तत्ते रुद्राय नमो अस्तु। इदं विष्णुरविचक्रमे त्रिधानतदेवतं तपोडवत्सपागन्तरे यन्नं विश्वा अवीब्ददस्वरद्दत्ततरङ्गिरः पतितव्यं पतीनां माजानागं दत्तनिम्बतिम् आभोवा गिरगं दत्तं विश्वाभूतान्यापप्राणावाहापप्रतिभः पुण्यवापोऽमृतवापस्सन्दाडावो विराडावस्मराडाविधः ब्रह्मानन्दं परमजगदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदिः साक्षिभयामि। देवदेव जगन्नाथ भक्ततरसायिनाथ स्थानातनाङ्गं देवेश अङ्गीकृतगानिते। नमो नमः सद्गुरु साई नमो नमः। ओम साई नमो नमः। श्री साई नमो नमः। जय जय साई नमो नमः। सद्गुरु साई नमो नमः। ओम सद्गुरु साई नमो नमः। व्याधिनीनां पतगे नभो नमः कगुभागनिषङ्गिनेः स्तेनानां पतगे नभो नमो निषङ्गिनैषिधिमते तस्कराणां पतगेभ्यो जिगाटं सद्भावुष्टतां पतगे नमो नमोऽसि मध्यो नक्तञ्चदद्दप्रकुन्तानां पतगे नभो नमो पुष्णभो नमो सद्भ्यो विद्यद्भ्यश्चभो नमो नम आसीनेभ्यः शयानेभ्यश्चभो नमो नमः स्वपद्भ्यो चाग्दद्भ्यश्चभो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्चभो नमो नमः स्वभाग्य च पगल्भाग्य च नमो जगन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसद्याय च नमो याम्याय च क्षेम्याय च नमो बुल्भद्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो सिंहाय च पशुपतये च नमो भुद्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्ते च कलिङ्गते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः दिगम्बरा दिगम्बरा